हरि ओं संस्कृतछात्राः संवेदमालिकायां नवमी कक्षा छात्रेभ्यः सर्वेभ्यः हार्दं स्वागतम्। अस्तु, सिद्धाः भवन्तु। अद्यतनपाठं वयं प्रार्थनया प्रारम्भं कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। सर्वे सिद्धाः सन्ति खलु? उत्सुकाः अपि सन्ति किल? अस्तु, तर्हि पुस्तकं, लेखनसामग्रीः च समीपे स्थापयन्तु। वयम् अद्यतनपाठस्य आरम्भं कुर्मः। वयं सर्वे जानीमः, भाषासु मुख्या मधुरा दिव्या गीर्वाणभारती, तस्यां हि काव्यं मधुरं, तस्मादपि सुभाषितम्। एतद् सुभाषितं वदति, सर्वासु भाषासु मुख्या अस्ति। का भाषा वदन्तु छात्राः? गीर्वाणभारती संस्कृतभाषा मुख्या अस्ति। तथैव मधुरा अस्ति। मधुरम् अर्थः स्वीट् इति अर्थः। दिव्या अस्ति, श्रेष्ठा भाषा अस्ति इति वयं सर्वे जानीमः। तस्यां भाषायां काव्यं बहु मधुरं। तेषु काव्येषु अपि सुभाषितम् अत्यन्तं मधुरम् इति सुभाषितकारः वदति। पश्यामः, तर्हि सुभाषितम् अर्थः कः इति ज्ञातुं भवन्तः सर्वे उत्सुकाः सन्ति खलु? अवश्यं ज्ञातव्यम् एव। सुभाषितं नाम संस्कृतभाषापद्यस्य श्लोकः इति नाम खलु। यः श्लोकः सार्वत्रिकमौल्ययुक्तः, सार्वकालिकसत्ययुतः, एतद् सर्वकालेषु अपि भवन्ति। तर्हि सुभाषितस्य पठनेन अस्माकं किमपि प्रयोजनम् अस्ति वा? अस्ति एव, अवश्यम् अस्ति। सुभाषितसङ्ग्रहं सकाले उपयुज्य भाषणकारः भवितुम् अर्हति, उत्तमभाषणकारः भवितुम् अर्हति। तथैव नीतिं जीवने अनुस्थाप्य श्रेष्ठः भवितुं शक्यते। एतस्य सुभाषितस्य अथवा एतेषां सुभाषितानां नीतिं यदि जीवने वयं पालयामः, श्रेष्ठः मनुष्यः नरः भवितुं शक्नुमः। अतः अवश्यं सुभाषितस्य पठनम् आवश्यकं खलु छात्राः? संस्कृतम् अनिच्छन्तः अपि जनाः सुभाषितविषये आदरं, गौरवं प्रकटयन्ति। संस्कृतभाषा इच्छा नास्ति चेदपि परन्तु सुभाषितस्य इच्छा बहु अस्ति, तथैव गौरवं प्रकटयन्ति इति सुभाषितस्य गरिमा। सुभाषितानां सुभाषितानि पश्यामः। किं किं तद् इति पश्यामः चेत् ज्ञातुम् उत्सुकाः सन्ति खलु? अहं प्रश्नान् पृच्छामि, अवश्यं सम्यक् रीत्या पश्यन्तु, शृण्वन्तु। द्राक्षा म्लानमुखी जाता, शर्करा चाश्मतां गता, सुभाषितरसस्याग्रे सुधा भीता दिवङ्गता। अत्यन्तं सम्यक् निरूपितम् अस्ति सुभाषितकारेण एतस्मिन् सुभाषिते। कः अर्थः? द्राक्षा, ग्रेप्स्, ಸುಭಾಷಿತಸ್ಯ ರಸಸ್ಯಾಗ್ರೆ, ಸುಭಾಷಿತದ ರಸವನ್ನು ನೋಡಿ ದ್ರಾಕ್ಷಿಯ ಮುಖವು ಬಾಡಿ ಹೋಯಿತು. ಮ್ಲಾನಮುಖಿ ಜಾತಾ ಇತ್ಯುಕ್ತೆ ಬಾಡಿ ಹೋಯಿತು. ಪಶ್ಯತು ಸುಭಾಷಿತಸ್ಯ ಗರಿಮಾ कीदृशी अस्ति इति। ತಥೈವ ಶರ್ಕರಾ ಚಾಶ್ಮತಾಂ ಗತ, ಸಕ್ಕರೆಯು ಕಲ್ಲಾಯಿತು. ಕಾ ಚಾಶ್ಮತಾಂ ಗತ? ಶರ್ಕರಾ ಚಾಶ್ಮತಾಂ ಗತ. ತಥೈವ ಸುಧಾ ಭೀತಾ ದಿವಂಗತ. ಸುಧಾ ಅರ್ಥಃ ಅಮೃತಂ. ಅಮೃತವು ಸ್ವರ್ಗಕ್ಕೆ ಓಡಿ ಹೋಯಿತು. ಎಷ್ಟು ಚೆನ್ನಾಗಿ ಹೇಳಿದ್ದಾರೆ ಈ ಸುಭಾಷಿತದಲ್ಲಿ. ಅತಃ ಸುಭಾಷಿತಸ್ಯ ರಸಃ ಅಸ್ಮಾಭಿಃ ಸರ್ವೈಃ ಅಪಿ ಪಾಲನೀಯಃ ಇತಿ ಸುಭಾಷಿತಕಾರः वदति। अन्यदेकं
बहु उत्तमं सुभाषितं जीवननिर्वहणार्थं तु अत्यन्तम् आवश्यकम् अस्ति। किं तद्? पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं। मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। पृथिव्याम् अस्यां भूमौ त्रीणि रत्नानि सन्ति। कति रत्नानि सन्ति? त्रीणि रत्नानि सन्ति। तानि कानि? छात्राः जानन्ति वा भवन्तः? अवश्यं जानीमः इदानीं। जलम्, अन्नं, सुभाषितं। त्रीणि रत्नानि कानि? जलम् इत्युक्ते वारि, नीरु अत्यन्तम् आवश्यकम् एव। एतद् जीवननिर्वहणार्थं जलम् अत्यन्तम् आवश्यकं। तथैव द्वितीयं किं? रत्नं किं द्वितीयं? वक्तुं शक्नुवन्ति भवन्तः? अन्नं। तत् किम्? अन्नम्। अन्नम् इत्युक्ते आहारः। जीवननिर्वहणार्थम् अन्नम् अत्यन्तम् आवश्यकम् अस्ति। तृतीयं रत्नं किं? बहु अत्यन्तं मधुरं श्रेष्ठम् अस्ति। सुभाषितं। सुष्ठुभाषितं, सुभाषितं। ज्येष्ठानां वचनं सुभाषितं। गुड् वर्ड्स् इति वदन्ति। सुभाषितम् अत्यन्तं श्रेष्ठं रत्नम् अस्ति इति सुभाषितकारः वदति। एतद् त्रीणि अपि रत्नानि सन्ति। एतानि त्रीणि रत्नानि जलम्, अन्नं, सुभाषितम् इति के वदन्ति? मूर्खाः वदन्ति वा अथवा सज्जनाः वदन्ति वा? पश्यामः, सज्जनाः वदन्ति। किम् इति वदन्ति? जलम्, अन्नं, सुभाषितम् एतानि त्रीणि रत्नानि पृथिव्यां रत्नानि सन्ति इति वदन्ति। परन्तु मूर्खाः ते तु एतानि रत्नानि पाषाणखण्डेषु सन्ति इति परिभावयन्ति, चिन्तयन्ति। सज्जनाः कानि रत्नानि इति चिन्तयन्ति? जलम्, अन्नं, सुभाषितं। परन्तु मूढाः किं चिन्तयन्ति? एतानि रत्नानि पाषाणखण्डेषु सन्ति इति परिभावयन्ति, चिन्तयन्ति। सत्यं। तर्हि वयं कानि रत्नानि इति चिन्तयामः, भावयामः, परिभावयामः? जलम्, अन्नं, सुभाषितम् इति रत्नानि इति वयं भावयामः। अस्तु वा? अवश्यं। तर्हि सुभाषितानि, एतानि सुभाषितानि कुत्र सन्ति इति प्रश्ने कृते तत्र तत्र सनातनकवीनां काव्येषु भवन्ति। केचन कवयः सुभाषितानि एव रचितवन्तः। आकलितसङ्ग्रहपुस्तकानि अपि भवन्ति। सुभाषितरत्नभाण्डागारः अस्ति। सुभाषितरत्नमञ्जरी अस्ति। सुभाषितसुधानिधिः अस्ति। सुभाषितरत्नावली इत्यादयः ग्रन्थाः, पुस्तकानि कति सन्ति? ज्ञानभण्डारः एव एतेषु पुस्तकेषु सन्ति। अतः अस्माभिः सर्वैः अपि एतानि पुस्तकानि पश्यन्तु, ज्ञानभण्डारः एव। अतः अस्माभिः सुभाषितानि अवश्यं पठनीयानि एव। तर्हि पश्यामः, अद्यतनपाठः कः? कः पाठः? कोऽपि वक्तुं शक्नोति? पुस्तकम् अस्ति समीपे, 13 पाठः। एषः पद्यपाठः वा गद्यपाठः वा? संस्कृतभाषायां द्विधा भवति। एकं तु किं गद्यपाठः, द्वितीयं पद्यपाठः। वयम् अद्य अस्मिन् पाठे पद्यपाठं पश्यामः। शीर्षिका का तर्हि पद्यपाठस्य? उत्सुकाः सन्ति एव भवन्तः पुस्तके पश्यन्तु कः पाठः इति। मार्गस्थो नावसीदति। वयम् एतद् विभागं कृत्वा पश्यामः चेत् कः नावसीदति? मार्गस्थः न अवसीदति। मार्गस्थः न
अवसीदति। अर्थः कः? मार्गस्थः न अवसीदति। अर्थः अवश्यं ज्ञातव्यः एव खलु छात्राः? सम्यक् शृण्वन्तु, मध्ये मध्ये प्रश्नान् पृच्छामि अहं। मार्गस्थः इत्युक्ते सन्मार्गप्रवर्तकः। सन्मार्गप्रवर्तकः कदापि नावसीदति, विनाशं न भवति। तस्य सन्मार्गप्रवर्तकस्य विनाशः न भवति, न विनश्यति। बहु सम्यक् अस्ति, शीर्षिका एव सम्यक् अस्ति। तर्हि कीदृशानि सुभाषितानि सन्ति इति पश्यामः चेत्, प्रथमं सुभाषितं पश्यामः। एतत् सुभाषितम् अस्ति, प्रत्यहं प्रत्यवेक्षेत नरश्चरितमात्मनः, किं नु मे पशुभिस्तुल्यं, किं नु सत्पुरुषैरिति। बहु सम्यक् अस्ति एतद् सुभाषितं। सम्यक् अर्थं जानीमः, पश्यामः। नरः, मानवः, प्रत्यहं प्रतिदिनं मे मम कार्यम् इत्युक्ते मम समस्तव्यवहारः किं पशुभिः तुल्यम् अस्ति वा, पशुसदृशम् अस्ति वा, पशुसमानम् अस्ति वा, मृगैः समानम् अस्ति वा, अथवा किं सत्पुरुषैः इति वा, सज्जनैः सदृशं वर्तते वा इति आत्मनः चरितं, स्व आत्मनः चरितं, स्वकीयं चरितं, जीवननिर्वहणं, स्वकीयं जीवननिर्वहणं प्रत्यवेक्षेत। प्रत्यवेक्षेत अर्थः विमर्शं कुर्यात्। किमिति वदन्ति? सः नरः प्रतिदिनं मम कार्यं, अस्माकं कार्यम् अथवा मम समस्तव्यवहारः, जीवननिर्वहणं किं पशुभिः सदृशम् अस्ति वा, अहं पशुसमानं कार्यं करोमि वा, अथवा सज्जनसमानं कार्यं करोमि वा। अतः सज्जनैः सदृशं कार्यं करणीयम् इति आत्मनः, स्व आत्मनः चरितं प्रतिदिनं प्रत्यवेक्षेत, विमर्शं कुर्यात् इति एतस्य सुभाषितस्य अर्थः। अस्मिन् सुभाषिते व्याकरण अंशः कः इति पश्यन्तु। प्रति प्लस् अहं, प्रत्यहं, यण् सन्धिः। प्रति प्लस् अवेक्षेत, प्रत्यवेक्षेत, यण् सन्धिः। तुल्यं समानं, सत्पुरुषः समानार्थकपदं सज्जनः। नरः मानवः, मनुष्यः इत्यादि नामानि पश्यामः। कः अर्थः? ನಾನು ಪ್ರಾಣಿಗೆ ಸಮನಾಗಿದ್ದೇನೆಯೇ, ಅಥವಾ ಸತ್ಪುರುಷರಂತಿದ್ದೇನೆಯೇ, ಅಥವಾ ಪ್ರಾಣಿಗಳಿಗೆ ಸಮಾನವಾಗಿದ್ದೇನೆಯೇ ಎಂದು ಮನುಷ್ಯನು ತನ್ನ ನಡತೆಯನ್ನು ಪ್ರತಿದಿನವೂ ಪರೀಕ್ಷಿಸಿಕೊಳ್ಳಬೇಕು. ಪ್ರತಿದಿನವೂ ಮನುಷ್ಯನು ತನ್ನ ಸ್ವಭಾವವನ್ನು ಪರಿಶೀಲಿಸಿಕೊಳ್ಳುತ್ತಿರಬೇಕು. ಇಂದು ನಾನು ಎಷ್ಟು ಪ್ರಮಾಣದಲ್ಲಿ ಪ್ರಾಣಿಗಳಂತೆ ಮತ್ತು ಎಷ್ಟು ಪ್ರಮಾಣದಲ್ಲಿ ಸಜ್ಜನರಂತೆ ನಡೆದುಕೊಂಡೆ ಎಂಬುದಾಗಿ ಆಗ ಕ್ರಮೇಣ ನಡತೆಯು ಸುಧಾರಿಸುತ್ತದೆ ಎಂಬುದು ಇದರ ಸಾರ. ಹಾಗಾಗಿ ಪ್ರತಿದಿನವೂ ನಮ್ಮ ಕೆಲಸವು ಪ್ರಾಣಿಗಳಿಗೆ ಹೋಲಿಸುತ್ತೇವೆಯೋ ಅಥವಾ ಸಜ್ಜನರ ಕೆಲಸಗಳಿಗೆ ಹೋಲಿಸುತ್ತೇವೆಯೋ ಅನ್ನೋದನ್ನು ನಾವು ಸದಾ ನೆನಪಿನಲ್ಲಿ ಇಟ್ಕೋಬೇಕು. अग्रिमं सुभाषितं पश्यामः। बहु सम्यक् अस्ति, इच्छा बहु इच्छा अस्ति मम। किं तद् सुभाषितम्? अनुगन्तुं सतां वर्त्मा कृत्स्नं यदि न शक्यते, स्वल्पमप्यनुगन्तव्यं मार्गस्थो नावसीदति। बहु सुन्दरेण लिखितम् अस्ति एतद् सुभाषितं। किं, कः अन्वयः कः? यदि सतां वर्त्मा, वर्त्मा अर्थः मार्गः, यदि सज्जनानां मार्गम् अथवा जीवनक्रमं कृत्स्नं, समग्रं, सम्पूर्णम्
अनुगन्तुम् अनुसर्तुं न शक्यते। सज्जनानां मार्गं समग्रम् अनुगन्तुम् अथवा अनुसर्तुं न शक्यते इत्युक्ते न साध्यं चेत् स्वल्पमपि किञ्चिदपि अनुगन्तव्यम् अर्थः अनुसरेत् अनुसर्तव्यं। किमर्थं चेत् मार्गस्थः मार्गे स्थितः सन्मार्गे प्रवर्तकः न अवसीदति न विनश्यति इत्युक्ते ध्येयं साधयति इति अर्थः। ध्येयसाधनार्थं सन्मार्गप्रवर्तकः भवेम, अवश्यं सन्मार्गप्रवर्तकः भवेम इति एतत् सुभाषितं वदति। अस्मिन् सुभाषिते व्याकरणांशः कः पश्यन्तु। वर्त्मन् इति पदं द्वितीया विभक्तिः एकवचनं मार्गः इति अर्थः कः मार्गः इति। सतां पुल्लिङ्गं षष्ठी विभक्तिः बहुवचनं। स्वल्पमपि प्लस् अनुगन्तव्यं स्वल्पमप्यनुगन्तव्यं यण् संधिः न प्लस् अवसीदति नावसीदति दीर्घसन्धिः। तथैव प्रत्ययान् वयं जानीमः एव कृदन्तप्रत्ययान् अनु प्लस् गम प्लस् तुमुन् अनुगन्तुम् अर्थः अनुसर्तुम् इति अर्थः। ओके अर्थः कः तर्हि ಏನು ಹಾಗಿದ್ರೆ ಇದರ ಮೀನಿಂಗ್ ಏನು ಅರ್ಥ ಏನು? ಸಜ್ಜನರು ನಡೆದ ದಾರಿಯನ್ನು ಪೂರ್ಣವಾಗಿ ಅನುಸರಿಸಲು ಕಷ್ಟವಾದರೆ ಸ್ವಲ್ಪವನ್ನಾದರೂ ಅನುಸರಿಸಬೇಕು. ಆ ದಾರಿ ಹಿಡಿದವನು ಎಂದೂ ಕೆಡುವುದಿಲ್ಲ. ಎಷ್ಟು ಚೆನ್ನಾಗಿ ಹೇಳಿದ್ದಾರೆ ಅಲ್ವಾ? ವಿವೇಕಾನಂದ ಸ್ವಾಮಿಗಳಂತಹ ಅನೇಕ ಮಹಾತ್ಮರು ನಮ್ಮ ದೇಶದಲ್ಲಿ ಆಗಿ ಹೋಗಿದ್ದಾರೆ. ಅವರು ತಮ್ಮ ಬದುಕಿನಲ್ಲಿ ಹೇಗೆ ನಡೆದುಕೊಂಡರೋ ಹಾಗೆಯೇ ಪೂರ್ಣವಾಗಿ ಅಲ್ಲದಿದ್ದರೂ ಸಾಧ್ಯವಾದಷ್ಟು ಹಾಗೆ ನಡೆದುಕೊಳ್ಳಬೇಕು ಎಂಬುದು ಈ ಸುಭಾಷಿತದ ಅರ್ಥ. ಎಷ್ಟು ಚೆನ್ನಾಗಿ ವರ್ಣಿಸಿದ್ದಾರೆ ಈ ಸುಭಾಷಿತದಲ್ಲಿ. ಅವಶ್ಯಂ ಅಸ್ಮಾಭಿಃ ಪಾಲನೀಯಂ ಏವ. तृतीयं सुभाषितम् अस्ति अत्यन्तम् अद्भुतं बहु सम्यक् अस्ति. भवन्तः अपि इच्छन्ति किल? छात्राः सम्यक् शृण्वन्तु. हर्षस्थानसहस्राणि भयस्थानशतानि च दिवसे दिवसे मूढम् आविशन्ति न पण्डितं. पश्यतु सम्यक् उक्तम् अस्ति. कः अर्थः अन्वयार्थः कः पश्यामः चेत् हर्षस्थानसहस्राणि सन्तोषकरसहस्रसन्निवेशाः च भयस्थानशतानि भयस्य शतसन्निवेशाः दिवसे दिवसे प्रतिदिनं मूढम् आविशन्ति मूर्खाणां सम्भवन्ति न पण्डितं किन्तु ज्ञानिनां न सम्भवन्ति. ज्ञानिनः सर्वदा स्थितप्रज्ञाः भूत्वा निर्लिप्ताः भवन्ति, सुखेन आनन्देन जीवन्ति, सुखेन आनन्देन जीवन्ति इति एतस्य सुभाषितस्य भावार्थः. बहु सम्यक् निरूपितम् अस्ति. सहस्रसन्निवेशाः भवन्तु नाम हर्षस्य सन्निवेशाः, तथैव भयस्य शतसन्निवेशाः भवन्ति. केषां भवन्ति? मूर्खाणां, ज्ञातं न पण्डितानां, ज्ञानिनां न सम्भवन्ति. ते सर्वे सर्वदा ज्ञानिनः स्थितप्रज्ञाः भूत्वा दुःखं सुखं द्वयमपि समानरीत्या पश्यन्ति. दुःखं यदा भवति तदा अधःपतनं न, सुखं यदा भवति उपरि गमनं न. सर्वदा स्थितप्रज्ञाः भवन्ति, समानरीत्या जीवनस्य निर्वहणं कुर्वन्ति इति एतस्य सुभाषितस्य अर्थः.
बहु सम्यक् अस्ति, अवश्यं कण्ठपाठः करणीयः एव। जीवननिर्वहणार्थम् अत्यन्तम् उत्तमं सुभाषितम् अस्ति। भवतां सर्वेषाम् अपि किल, तथैव पश्यामः। एतस्य सुभाषितस्य व्याकरण अंशं पश्यामः। पंडितः अर्थः कोविदः, समानार्थकपदं किं? कोविदः। भयं विरुद्धार्थकपदं किं? धैर्यं। भयं विरुद्धार्थकपदं धैर्यं। दिवसः समानार्थकपदं किं? दिनं। मूढः विरुद्धार्थकपदं किं? प्राज्ञः। मूढः समानार्थकपदं किं? मूर्खः। हर्षस्य स्थानं, हर्षस्य स्थानं, हर्षस्थानं तत्पुरुषसमासः। कः समासः? तत्पुरुषसमासः। आविशन्ति इति क्रियापदं लट् लकारः प्रथमपुरुषः बहुवचनम्। एतस्य अर्थं पश्यामः। ಸಂತೋಷವನ್ನು ಉಂಟು ಮಾಡುವ ಸಾವಿರಾರು ಪ್ರಸಂಗಗಳು ಮತ್ತು ಭಯವನ್ನು ಹುಟ್ಟಿಸುವ ನೂರಾರು ಸಂದರ್ಭಗಳು ಮೂರ್ಖನಿಗೆ ಪ್ರತಿದಿನವೂ ಒದಗಿ ಬರುತ್ತವೆಯೇ ಹೊರತು ಪಂಡಿತನಿಗಲ್ಲ. ಸೊ ಪಂಡಿತಃ ಅಂದರೆ ಯಾರು? ಜ್ಞಾನಿಗಳು. ಅವರಿಗೆ ಯಾವಾಗಲೂ ಕೂಡ ಏತಾದೃಶ ಸಂದರ್ಭಗಳು ಬರುವುದಿಲ್ಲ. ಯಾವ ಥರ ಸಂದರ್ಭಗಳು? ಸಂತೋಷವನ್ನು ಉಂಟು ಮಾಡುವ ಸಾವಿರಾರು ಪ್ರಸಂಗಗಳು ಹಾಗೂ ಭಯವನ್ನು ಹುಟ್ಟಿಸುವ ನೂರಾರು ಸಂದರ್ಭಗಳು ಮೂರ್ಖನಿಗೆ ಮಾತ್ರ ಒದಗಿ ಬರುತ್ತೆಯೇ ಹೊರತು ಪಂಡಿತನಿಗಲ್ಲ ಅಂತ ಈ ಸುಭಾಷಿತದಲ್ಲಿ ಹೇಳ್ತಾರೆ. ಪಂಡಿತನು ಯಾವಾಗಲೂ ಸ್ಥಿತಪ್ರಜ್ಞನಾಗಿರ್ತಾನೆ. ಸಂತೋಷವಾದರೆ ಹಿಗ್ಗದೆ, ದುಃಖವಾದಾಗ ಕುಗ್ಗದೇ ಇರ್ತಾನೆ. ಆದರೆ ಮೂರ್ಖನಿಗೆ ಇವೆರಡೂ ಪ್ರಸಂಗಗಳಲ್ಲಿ ಹಿಗ್ಗುವ ಕುಗ್ಗುವ ಅತಿರೇಕವನ್ನು ಹೊಂದಿರುತ್ತಾನೆ ಎಂದರ್ಥ. ಚತುರ್ಥಂ ಶ್ಲೋಕಂ ಪಶ್ಯಾಮಃ. ನಾಭಿಷೇಕೋ ನ ಸಂಸ್ಕಾರಃ ಸಿಂಹಸ್ಯ ಕ್ರಿಯತೆ ವನೆ ವಿಕ್ರಮಾರ್ಜಿತ ಸತ್ವಸ್ಯ ಸ್ವಯಮೇವ ಮೃಗೇಂದ್ರತ. बहु उत्तमम् अस्ति. सम्यक् पश्यन्तु छात्राः, अवश्यं पालनीयम् एव अस्माभिः. तर्हि को अर्थः? सिंहस्य, वनराजस्य, वनराजः, वनम् इत्युक्ते अरण्यं, वनराजस्य वने अरण्ये अभिषेकः, अर्थः पट्टाभिषेकः, अभिषेकः संस्कारः, पट्टाभिषेकः संस्कारः न क्रियते, न कुर्वन्ति, कोऽपि न करोति. सः विक्रमार्जितसत्त्वस्य स्वस्य पराक्रमस्य कारणतः एव स्वयमेव, स्वयमेव इत्युक्ते स्वतः, स्वतः एव मृगेन्द्रता, मृगराजस्य पदं प्राप्नोति. सो सिंहः वने, सिंहस्य अभिषेकः संस्कारः कदापि केनापि न क्रियते. सः सिंहः स्वस्य पराक्रमस्य, स्वस्य परिश्रमेण, स्वस्य सामर्थ्येन सः एव स्वयमेव मृगराजपदं प्राप्नोति इति अर्थः. अतः अस्माभिः अस्माकं स्वसामर्थ्येन, स्वशक्त्या, स्वपरिश्रमेण उत्तमं पदं प्राप्तव्यम् इति एतत् सुभाषितम् अस्मान् बोधयति. व्याकरणांशं पश्यामः. न प्लस् अभिषेकः, नाभिषेकः, सवर्णदीर्घसन्धिः. विक्रम प्लस् अर्जित, सवर्णदीर्घसन्धिः. अभिषेकः अर्थः समानार्थकपदं किं? पट्टाभिषेकः. विक्रमः एतस्य समानार्थकपदं किं? पराक्रमः. मृगाणाम् इन्द्रः, मृगेन्द्रः एतद् तत्पुरुषसमासः. पश्यामः अर्थं पुनरेकवारं. ಕಾಡಿನಲ್ಲಿ ಸಿಂಹಕ್ಕೆ ಪಟ್ಟಾಭಿಷೇಕವನ್ನಾಗಲಿ ಸಂಸ್ಕಾರಗಳನ್ನಾಗಲಿ ಯಾರೂ ಮಾಡೋದಿಲ್ಲ. ಆದರೂ ತನ್ನ ಸಾಮರ್ಥ್ಯದಿಂದಲೇ ಅದಕ್ಕೆ ಮೃಗೇಂದ್ರತ್ವವು ದೊರಕಿದೆ. ಕಾಡಿನ ರಾಜ ಎಂದು ಹೆಸರಾದ ಸಿಂಹಕ್ಕೆ
ಯಾರೂ ತರಬೇತಿಯನ್ನಾಗಲಿ ರಾಜ್ಯಾಭಿಷೇಕವನ್ನಾಗಲಿ ಯಾರೂ ಮಾಡುವುದಿಲ್ಲ. ಆದರೂ ಅದು ಪ್ರಾಣಿಗಳ ದೊರೆಯೇ ಆಗಿದೆ. ಅದು ತನ್ನ ಶಕ್ತಿ ಸಾಮರ್ಥ್ಯಗಳಿಂದಲೇ ಆ ಸ್ಥಾನವನ್ನು ಪಡೆದುಕೊಂಡಿದೆ. ಅಂತೆಯೇ ಮನುಷ್ಯನ ಸ್ಥಾನಮಾನಗಳೂ ಹೀಗೆ ಬರಬೇಕು ಎಂಬುದು ಈ ಸುಭಾಷಿತದ ಸಾರಾಂಶ. ಎಷ್ಟು ಚೆನ್ನಾಗಿ ವರ್ಣನೆ ಮಾಡಿದ್ದಾರೆ ನೋಡೋಣ. ಅಗ್ರೆ ಪಶ್ಯಾಮಃ ಪುನರ್ಮನನಂ ತು ಅಸ್ಮಾಕಂ ಅವಶ್ಯಕಂ ಏವ. ಚತುರ್ಣಾಂ ಸುಭಾಷಿತಾನಾಂ ಅಭ್ಯಾಸಃ ಅಭವತ್. ಪುನರ್ಮನನಂ ಪಶ್ಯಾಮಃ. ಏಕವಾಕ್ಯೇನ ಉತ್ತರತ. ಏಕವಾಕ್ಯೇನ ಉತ್ತರತ. ತರ್ಹಿ ಪ್ರಶ್ನಃ ಕಃ? वने कस्य संस्कारः न क्रियते? वने सिंहस्य संस्कारः न क्रियते किल, न वा? अस्तु. नरः प्रत्यहं किं प्रत्यवेक्षेत? नरः प्रत्यहम् आत्मनः प्रत्यवेक्षेत. अन्यदेकं क्रियाकलापं पश्यामः. सन्धिं विभज्य नाम लिखत. प्रत्यवेक्षेत. प्रति प्लस अवेक्षेत यण् संधिः. नैतादृशाः. न प्लस एतादृशाः. नैतादृशाः वृद्धिसन्धिः. नावसीदति. न प्लस अवसीदति. नावसीदति सवर्णदीर्घसन्धिः. विक्रमार्जितः. विक्रमा प्लस अर्जितः. विक्रमार्जितः सवर्णदीर्घसन्धिः. अन्यदेकं गृहकार्यम् अहम् अवश्यं वदामि. पर्यायपदानि लिखत. समानार्थकपदं लिखत. एतेषां पदानां समानार्थकपदं लिखत. कानि तानि पदानि? प्रथममस्ति नरः, वर्त्मा, करः, मूर्खः, मित्रं, गगनम्. एतदेकं गृहकार्यं समानार्थकपदं लिखत. सर्वेषां पदानां बहु सुलभम् अस्ति. एतद् लिखत. द्वितीयं किम् अस्ति? श्रीशङ्कराचार्यकृतानि अन्यस्तोत्राणि पठन्तु. बहु उत्तमानि सन्ति. मनसः आनन्दः भवति. अन्यदेकं गृहकार्यम् अवश्यं करणीयम् एव. तात्पर्यं लिखत. सर्वेषां स्तोत्राणां तात्पर्यं कन्नडभाषायाम् अथवा आङ्ग्लभाषायां वा लिखत. कण्ठगतं लिखत. एतानि स्तोत्राणि स्मृत्वा कण्ठपाठं कृत्वा स्मृत्वा सर्वाणि अपि स्तोत्राणि विना दोषं लिखत. गीता हेगडे, संस्कृतशिक्षिका, श्री ज्ञानाक्षी विद्यानिकेतनं, राजराजेश्वरी नगर, बेंगळूरु. सर्वेभ्यः धन्यवादाः.